श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ द्वादशोऽध्यायः। रघुगण उवाच। नमो नमः कारणविग्रहाय स्वरूपतुच्छीकृतविग्रहाय नमो वधूतद्विजबन्धुलिङ्ग निगूढनित्यानुभवाय तुभ्यं। ज्वरामयार्तस्य यथा गदं सत् निदाघदग्धस्य यथा हिमाम्भः कुदेहमाना हि विदष्टदृष्टेः ब्रह्मन्वचस्ते मृतमौषधं मे। तस्मात् भवन्तं मम संशयार्थं प्रक्ष्यामि पश्चादधुना सुबोधम्। अध्यात्मयोगग्रथितं तवोक्तम् आख्याहि कौतूहलचेतसो मे। यदाह योगेश्वर दृश्यमानं क्रियाफलं सद्व्यवहारमूलं न ह्यञ्जसा तत्त्वविमर्शनाय भवानमुष्मिन् भ्रमते मनो मे। ब्राह्मण उवाच। अयं जनो नाम चलन् पृथिव्यां यः पार्थिवः पार्थिवकस्य हेतोः तस्यापि चाङ्घ्र्योरधिगुल्फजङ्घ जाणूरुमध्योरशिरोधरांसाः अंसेधिदार्वीशिबिका च यस्यां सौवीरराजेत्यपदेश आस्ते। यस्मिन् भवान् रूढनिजाभिमानो राजास्मि सिन्धुष्विति दुर्मदान्धः शोच्यानि मास्त्वम् अधिकष्टदीनानि विष्ट्यानि गृह्णन्निरनुग्रहोऽसि। जनस्य गोप्तास्मि विकथमानो न शोभसे वृद्धसभासु धृष्टः यदाक्षितावेव चराचरस्य विदामनिष्ठां प्रभवञ्च नित्यं तन्नामतोऽन्यद्व्यवहारमूलं निरूप्यतां सत्क्रियजानुमेयम्। एवं निरुक्तं क्षितिशब्दवृत्तम् असन्निधानात् परमाणवो ये अविद्यया मनसा कल्पितास्ते येषां समूहेन कृतो विशेषः। एवं कृशं स्थूलमनुर्बृहद्यते असच्च सज्जीवमजीवमन्यते द्रव्यस्वभावाशयकालकर्म नाम्ना जयावेहि कृतं द्वितीयं। ज्ञानं विशुद्धं परमार्थमेकम् अनन्तरं त्वबहिर्ब्रह्मसत्यं प्रत्यक्प्रशान्तं भगवच्छब्दसंज्ञं यद्वासुदेवं कवयो वदन्ति। रघुगणैतत्तपसा न याति न चेज्जया निर्वपणात् गृहाद्वा न छन्दसा नैव जलाग्निसूर्यैः विना महत्पादरजोऽभिषेकं। यत्रोत्तमश्लोकगुणानुवादः प्रस्तूयते ग्राम्यकथाविघातः निषेव्यमानो निदिनं मुमुक्षोः मतिं सतीं यच्छति वासुदेवे। अहं पुरा भरतो नाम राजा विमुक्तदृष्टश्रुतसङ्गबन्धः आराधनं भगवत ईहमानो मृगो भवं मृगसङ्गाद्धतार्थः। सामा स्मृतिर्मृगदेहेऽपि वीर कृष्णार्चनप्रभवानो जहाति। अथो अहं जनसङ्गादसङ्गो विशङ्कमानो विवृतश्चरामि तस्मान्नरो असङ्गसुसङ्गजात ज्ञानासिनेहैव विवर्क्णमोहः। हरिं तदीह कथनश्रुताभ्यां लब्धस्मृतिर्यात्यतिपारमध्वनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे द्वादशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।